ओम शुक्रंते अन्यजरतंते अन्यदिशरूपे अनितिगुरिवासी विश्वाभिमाजामसत्तथा को भद्राते कुशन निहरातेस्तु इंद्राणी मासुनानि सुभद्रे महामश्रवम् यस्या परञ्जनजनसामरदेवतिः इन्द्रमरुत्वयः हिमं यथा शार्यादेव वसुतस्या तव प्रणीतिरवशोरशर्मन्नाविवासस्य अधिदेवता प्रत्यधिदेवता कहिता शुक्रग्रहं शान्तं सानुधं सवाहं शुक्रग्रहमावाहयामि स्थापयामि पूजयामि चपटि शनि अरिष्टेतु सम्प्राप्ते शनि पूजं च कारयेत् शनिध्यानं प्रवक्ष्यामि मम सहकुटुम्बस्य प्राणपीडा उपशान्तये ओम शमक्तिरक्तिभिस्तरच्छन्दस्तवसूर्यः शम्बातो वात्रपापस्मृतः यमानसोमगुण्डरुदयमानभूता हविः नमः हरिज्ञो गच्छत्यग्निरुद्वारङ्कृतः प्रजापतिर्तदेतान्यो विश्वाजातानि प्रजा बभूव कामास्ति भूमस्तन्नोऽस्तु वयकुस्यामपतजोरीणाम् अधिदेवता प्रत्यधिदेवता कहिता शनैश्चरग्रहं सान्वं सानुधं सवाहनं शनैश्चरग्रहमावाहयामि स्थापयामि पूजयामि चपटे राहु अरिष्टेतु सम्प्राप्ते राहु पूजं च कारयेत् राहुध्यानं प्रवक्ष्यामि मम सहकुटुम्बस्य नेत्रपीडा उपशान्तये ओम कयावशुक्रापुपदुति सदा प्रसखा कयाचिष्टजावृता आयङ्गौ पुष्यरग्रमीत सन्मातरं पुनः इतरं च प्रविन्सुवः नमोऽस्तु सर्पेभ्यो ये ये अंतरिक्षे ये तेभ्यः सर्पेभ्यो नमः अधिदेवता प्रत्यधिदेवता कहिता राहुग्रहं साङ्गं सानुधं सवाहनं सशक्तिं पत्नी पुत्रपरिवारसमेतं राहुग्रहमावाहयामि स्थापयामि पूजयामि चपटि केतु अरिष्टेतु सम्प्राप्ते केतु पूजं च कारयेत् केतुध्यानं प्रवक्ष्यामि मम सहकुटुम्बस्य ज्ञानपीडा उपशान्तये ओम केतुं कुर्वन्न केतवेशो मर्यावेशते समुषद्भिरजाविधाः सचित्रचित्रं चतुरं तमस्मै नक्षत्रचित्रं प्रयोधां चन्द्रं रजिं पुरवीरं बृहन्तं चतुर्चन्द्राभिर्मृतेजस्व ब्रह्मादेवानां पदवीप्रवीणां सजुप्राणां महिषो मृगाणां श्यनो वृद्धानां विश्वसिद्धिगुणानां विजोपविक्रमस्येतरेवन्नो केतुगणमावाहयामि स्थापयामि पूजयामि ओम इन्द्रं वो विश्वदस्त्रयभामहे जनेभ्यः अस्माकमस्तु केवलः प्राग्दिक्पालकम् इंद्रं सान्गं सानुधं सवाहनं इंद्रं लोकपालकमावाहयामि स्थापयामि पूजयामि अग्निं दूतं प्रणेमहे होतारं विश्ववेदसम् अस्य यज्ञस्य कृतम् अग्नेयदिक्पालकम् अग्निमावाहयामि स्थापयामि पूजयामि यमानिसोमगुण्डरुदयमानभूता हविः यमगुं हरिज्ञो गच्छत्यग्निदूतो अरङ्कृतः दक्षिणदिक्पालकं यममावाहयामि स्थापयामि पूजयामि मोषणपरागं निवृत्तिं सान्गं सानुधं सवाहनं निवृत्तिदिक्पालकं निवृत्तिमावाहयामि स्थापयामि पूजयामि